जयत्यति बलो रामो लक्ष्मणस्य महाबलः राजा जयति सुग्रीवो राघवेणाभिपालितः दासोऽहं कंसलेन्द्रस्य रामस्य क्लिष्टकर्मणः हनुमान् शत्रुसैन्यानां निहन्ता मारुतात्मजः न रावणसहस्रं मे युद्धेति प्रतिबलं भवे शिलाभिस्फुटहरतः वानरैश्यसहस्रशः अद्वैत्वां पुरीं लङ्काम् अभिवामत मैथिलीं समृद्धातो गविष्यामि निशतां सर्वरक्षसां ततो रावणनीतायाः सीतायाः सर्वकर्षणः हे पदमं विष्णुं चारणाचरिते पते राम राम जय राजा राम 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 जय सीता राम जय राजा राम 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 जय सीता राम श्री